नमस्ते शुभसायं सर्वेभ्यः व्योमा संस्कृतपाठशालायां स्वागतमस्ति। सर्वेभ्यः मम नमस्काराः। वयम् अत्र बहुभ्यः दिनेभ्यः शब्दानां धातूनाम् अध्ययनं कुर्वन्तः स्मः। तत्रापि वयं बहूनां शब्दानाम् एवमेव बहूनां धातूनां वयं पठनं कृतवन्तः। धातूनां तु लट्लकारे लोट्लकारे च वयम् अध्ययनं कृतवन्तः। इदानीं लङ्लकारस्य अध्ययनं कुर्वन्तः स्मः। एवमेव शब्दानाम् अपि वयं बहूनां शब्दानाम् अध्ययनं कृतवन्तः। स्तरद्वयं वयं समापितवन्तः। इदानीं तृतीये स्तरे वयं स्मः। कक्षायाः आरम्भात् पूर्वं वयं भगवत्याः सरस्वत्याः प्रार्थनां कृत्वा कक्षायाः आरम्भं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सर्वेभ्यः नमस्काराः। वयम् अद्य आदौ शब्दान् वयं पठामः। द्वितीयस्तरे यान् शब्दान् वयं पठितवन्तः तान् एकवारं वयं पुनः स्मरणं कृत्वा मननं कृत्वा अग्रिमं तृतीयं स्तरं प्रति गच्छामः। इदानीं वयम् एकैकशः एकैकस्य शब्दस्य पारायणं कुर्मः। अहं वदामि, भवन्तः अपि मया सह अनुवदन्तु। प्रायशः सर्वेपि इदानीं शब्दान् जानन्ति इति अहं चिन्तयामि। अहं वदन् गच्छामि, भवन्तः अपि मया सह अनुवदन्तु। एकैकं शब्दमपि अनुवदन्तः वयम् अग्रे गच्छामः। चकारान्तः पुंलिङ्ग जलमुच् शब्दः जलमुख जलमुचौ जलमुचः इति प्रथमा। हे जलमुख हे जलमुचौ हे जलमुचः इति संबोधना। जलमुचं जलमुचौ जलमुचः इति द्वितीया। जलमुचा जलमुभ्यां जलमुग्भिः इति तृतीया। जलमुचे जलमुग्भ्यां जलमुग्भ्यः इति चतुर्थी। जलमुचः जलमुग्भ्यां जलमुग्भ्यः इति पंचमी। जलमुचः जलमुचोः जलमुचाम् इति षष्ठी। जलमुची जलमुचोः जलमुक्षु इति सप्तमी। जकारान्तः पुंलिङ्ग वणिज् शब्दः वणिक् वणिजौ वणिजः इति प्रथमा। हे वणिक् हे वणिजौ हे वणिजः इति संबोधना। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजा वणिभ्यां वणिग्भिः इति तृतीया। वणिजे वणिभ्यां वणिभ्यः इति चतुर्थी। वणिजः वणिभ्यां वणिभ्यः इति पंचमी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजि वणिजोः वणिक्षु इति सप्तमी। तकारान्तः पुंलिङ्ग मरुत् शब्दः मरुत् मरुतौ मरुतः इति प्रथमा। हे मरुत् हे मरुतौ हे मरुतः इति संबोधना। मरुतं मरुतौ मरुतः इति द्वितीया। मरुता मरुद्भ्यां मरुद्भिः इति तृतीया। मरुते मरुद्भ्यां मरुद्भ्यः इति चतुर्थी। मरुतः मरुद्भ्यां मरुद्भ्यः इति पंचमी। मरुतः मरुतोः मरुताम् इति षष्ठी। मरुति मरुतोः मरुत्सु इति सप्तमी। तकारान्तः पुंलिङ्ग धीमत् शब्दः धीमान् धीमन्तौ धीमन्तः इति प्रथमा। हे धीमन् हे धीमन्तौ हे धीमन्तः इति संबोधना। धीमन्तं धीमन्तौ धीमतः इति द्वितीया।
धीमता धीमद्भ्यां धीमद्भिः इति तृतीया, धीमते धीमद्भ्यां धीमद्भ्यः इति चतुर्थी, धीमतः धीमद्भ्यां धीमद्भ्यः इति पंचमी, धीमतः धीमतोः धीमताम् इति षष्ठी, धीमति धीमतोः धीमत्सु इति सप्तमी। दकारान्त पुंलिंग सुहृद शब्दः सुहृद सुहृदौ सुहृदः इति प्रथमा, सुहृत् सुहृदौ सुहृदः इति संबोधना, सुहृदं सुहृदौ सुहृदः इति द्वितीया, सुहृदा सुहृद्भ्यां सुहृद्भिः इति तृतीया, सुहृदे सुहृद्भ्यां सुहृद्भ्यः इति चतुर्थी, सुहृदः सुहृद्भ्यां सुहृद्भ्यः इति पंचमी, सुहृदः सुहृदोः सुहृदाम् इति षष्ठी, सुहृदी सुहृदोः सुहृत्सु इति सप्तमी। नकारान्तः पुंलिंग आत्मन् शब्दः, आत्मा आत्मानौ आत्मानः इति प्रथमा, हे आत्मन् हे आत्मानौ हे आत्मानः इति संबोधना, आत्मानम् आत्मानौ आत्मनः इति द्वितीया, आत्मना आत्मभ्याम् आत्मभिः इति तृतीया, आत्मने आत्मभ्याम् आत्मभ्यः इति चतुर्थी, आत्मनः आत्मभ्याम् आत्मभ्यः इति पंचमी, आत्मनः आत्मनोः आत्मनाम् इति षष्ठी, आत्मनि आत्मनोः आत्मसु इति सप्तमी। नकारान्तः पुंलिंग गुणिन् शब्दः, गुणी गुणिनौ गुणिनः इति प्रथमा, हे गुणिन् हे गुणिनौ हे गुणिनः इति संबोधना, गुणिनं गुणिनौ गुणिनः इति द्वितीया, गुणिना गुणिभ्यां गुणिभिः इति तृतीया, गुणिने गुणिभ्यां गुणिभ्यः इति चतुर्थी, गुणिनः गुणिभ्यां गुणिभ्यः इति पंचमी, गुणिनः गुणिनोः गुणिनाम् इति षष्ठी, गुणिनि गुणिनोः गुणिषु इति सप्तमी। तकारान्तः पुंलिंग मरुत् शब्दः, महत् शब्दः, महान् महान्तौ महान्तः इति प्रथमा, हे महन् हे महान्तौ हे महान्तः इति संबोधना, महान्तं महान्तौ महतः इति द्वितीया, महता महद्भ्यां महद्भिः इति तृतीया, महते महद्भ्यां महद्भ्यः इति चतुर्थी, महतः महद्भ्यां महद्भ्यः इति पंचमी, महतः महतोः महताम् इति षष्ठी, महति महतोः महत्सु इति सप्तमी। नकारान्तः पुंलिंग राजन् शब्दः, राजा राजानौ राजानः इति प्रथमा, हे राजन् हे राजानौ हे राजानः इति संबोधना, राजानं राजानौ राज्ञः इति द्वितीया, राज्ञा राजभ्यां राजभिः इति तृतीया, राज्ञे राजभ्यां राजभ्यः इति चतुर्थी, राज्ञः राजभ्यां राजभ्यः इति पंचमी, राज्ञः राज्ञोः राज्ञाम् इति षष्ठी, राज्ञी राजनी राज्ञोः राजसु इति सप्तमी। चकारान्त स्त्रीलिंग वाच् शब्दः, वाक् वाचौ वाचः इति प्रथमा, हे वाक् हे वाचौ हे वाचः इति संबोधना, वाचं वाचौ वाचः इति द्वितीया, वाचा वाग्भ्यां वाग्भिः इति तृतीया, वाचे वाग्भ्यां वाग्भ्यः इति चतुर्थी, वाचः वाग्भ्यां वाग्भ्यः इति पंचमी, वाचः वाचोः वाचाम् इति षष्ठी, वाची वाचोः वाक्षु इति सप्तमी। जकारान्त स्त्रीलिंग सृज शब्दः,
सृक् सृजौ सृजः इति प्रथमा सृक् सृजौ सृज हे सृक् हे सृजौ हे सृजः इति संबोधना सृजं सृजौ सृजः इति द्वितीया सृजा सृग्भ्यां सृग्भिः इति तृतीया सृजे सृग्भ्यां सृग्भ्यः इति चतुर्थी सृजः सृग्भ्यां सृग्भ्यः इति पञ्चमी सृजः सृजोः सृजाम् इति षष्ठी सृजि सृजोः सृक्षु इति सप्तमी तकारान्त स्त्रीलिंग सरित् शब्दः सरित् सरितौ सरितः इति प्रथमा हे सरित् हे सरितौ हे सरितः इति संबोधना सरितं सरितौ सरितः इति द्वितीया सरिते सरिता सरिद्भ्यां सरिद्भिः इति तृतीया सरिते सरिद्भ्यां सरिद्भ्यः इति पञ्चमी इति चतुर्थी सरितः सरिद्भ्यां सरिद्भ्यः इति पञ्चमी सरितः सरितोः सरिताम् इति षष्ठी सरिति सरितोः सरित्सु इति सप्तमी दकारान्त स्त्रीलिंग शरद शब्दः शरत् शरदौ शरदः इति प्रथमा हे शरत् हे शरदौ हे शरदः इति संबोधना शरदं शरदौ शरदः इति द्वितीया शरदा शरद्भ्यां शरद्भिः इति तृतीया शरदे शरद्भ्यां शरद्भ्यः इति चतुर्थी शरदः शरद्भ्यां शरद्भ्यः इति पञ्चमी शरदः शरदोः शरदाम् इति षष्ठी शरदि शरदोः शरत्सु इति सप्तमी सकारान्त नपुंसकलिंग मनस् शब्दः मनः मनसि मनांसि इति प्रथमा हे मनः हे मनसि हे मनांसि इति संबोधना मनः मनसि मनांसि इति द्वितीया मनसा मनोभ्यां मनोभिः इति तृतीया मनसे मनोभ्यां मनोभ्यः इति चतुर्थी मनसः मनोभ्यां मनोभ्यः इति पञ्चमी मनसः मनसोः मनसाम् इति षष्ठी मनसि मनसोः मनस्सु इति सप्तमी नकारान्त नपुंसकलिंग कर्मन् शब्दः कर्म कर्मणि कर्माणि इति प्रथमा हे कर्मन् हे कर्म हे कर्मणि हे कर्माणि इति संबोधना कर्म कर्मणि कर्माणि इति द्वितीया कर्मणा कर्मभ्यां कर्मभिः इति तृतीया कर्मणे कर्मभ्यां कर्मभ्यः इति चतुर्थी कर्मणः कर्मभ्यां कर्मभ्यः इति पञ्चमी कर्मणः कर्मणोः कर्मणाम् इति षष्ठी कर्मणि कर्मणोः कर्मसु इति सप्तमी नकारान्त नपुंसकलिंग नामन् शब्दः नाम नाम्नि नामनि नामानि इति प्रथमा हे नामन् हे नाम हे नाम्नि हे नामनि हे नामानि इति संबोधना नाम नाम्नि नामनि नामानि इति द्वितीया नाम्ना नामभ्यां नामभिः इति तृतीया नाम्ने नामभ्यां नामभ्यः इति चतुर्थी नाम्नः नामभ्यां नामभ्यः इति पञ्चमी नाम्नः नाम्नोः नाम्नाम् इति षष्ठी नाम्नि नामनि नाम्नोः नामसु इति सप्तमी मकारान्तः पुंलिंग इदं शब्दः अयम् इमौ इमे इति प्रथमा इमम् एनम् इमौ एनौ इमान् एनान् इति द्वितीया अनेन एनेन आभ्याम् एभिः इति तृतीया अस्मै आभ्याम् एभ्यः इति चतुर्थी अस्मात् आभ्याम् एभ्यः इति पञ्चमी अस्य अनयोः एनयोः एषाम् इति षष्ठी अस्मिन् अनयोः एनयोः एषु इति सप्तमी मकारान्त स्त्रीलिंग इदं शब्दः इयम् इमे इमाः इति प्रथमा इमाम् एनाम् इमे
एने इमाः एनाः इति द्वितीया अनया एनया आभ्याम् आभिः इति तृतीया अस्यै आभ्याम् आभ्यः इति चतुर्थी अस्याः आभ्याम् आभ्यः इति पञ्चमी अस्याः अनयोः एनयोः आसाम् इति षष्ठी अस्याम् अनयोः एनयोः आसु इति सप्तमी मकारान्त नपुंसकलिङ्ग इदं शब्दः इदम् इमे इमानि इति प्रथमा इदम् एनत् इमे एने इमानि एनानि इति द्वितीया अनेन एनेन आभ्याम् एभिः इति तृतीया अस्मै आभ्याम् एभ्यः इति चतुर्थी अस्मात् आभ्याम् एभ्यः इति पञ्चमी अस्य अनयोः एनयोः एषाम् इति षष्ठी अस्मिन् अनयोः एनयोः एषु इति सप्तमी सकारान्तः पुंलिङ्ग अदस् शब्दः असौ अमु अमी इति प्रथमा अमुम् अमू अमून् इति द्वितीया अमुना अमूभ्याम् अमीभिः इति तृतीया अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी अमुष्मात् अमूभ्याम् अमीभ्यः इति पञ्चमी अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्मिन् अमुयोः अमीषु इति सप्तमी सकारान्तस्त्रीलिङ्ग अदस् शब्दः असौ अमू अमूः इति प्रथमा अमूम् अमू अमूः इति द्वितीया अमुया अमूभ्याम् अमूभिः इति तृतीया अमुष्यै अमूभ्याम् अमूभ्यः इति चतुर्थी अमुष्याः अमूभ्याम् अमूभ्यः इति पञ्चमी अमुष्याः अमुयोः अमूषाम् इति षष्ठी अमुष्याम् अमुयोः अमूषु इति सप्तमी सकारान्त नपुंसकलिङ्ग अदस् शब्दः अदः अमु अमूनि इति प्रथमा अदः अमु अमूनि इति द्वितीया अमुना अमूभ्याम् अमीभिः इति तृतीया अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी अमुष्मात् अमूभ्याम् अमीभ्यः इति पञ्चमी अमुष्य अमुयोः अमीषाम् इति षष्ठी अमुष्मिन् अमुयोः अमीषु इति सप्तमी तकारान्तः पुंलिङ्ग भवत् शब्दः भवान् भवन्तौ भवन्तः इति प्रथमा हे भवन् हे भवन्तौ हे भवन्तः इति संबोधना भवन्तं भवन्तौ भवतः इति द्वितीया भवता भवद्भ्यां भवद्भिः इति तृतीया भवते भवद्भ्यां भवद्भ्यः इति चतुर्थी भवतः भवद्भ्यां भवद्भ्यः इति पञ्चमी भवतः भवतोः भवताम् इति षष्ठी भवति भवतोः भवत्सु इति सप्तमी ईकारान्तस्त्रीलिङ्ग भवती शब्दः भवती भवत्यौ भवत्यः इति प्रथमा हे भवति हे भवत्यौ हे भवत्यः इति संबोधना भवतीं भवत्यौ भवतीः इति द्वितीया भवत्या भवतीभ्यां भवतीभिः इति तृतीया भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी भवत्याः भवतीभ्यां भवतीभ्यः इति पञ्चमी भवत्याः भवत्योः भवतीनाम् इति षष्ठी भवत्यां भवत्योः भवतीषु इति सप्तमी इकारान्तः पुंलिङ्ग सखि शब्दः सखा सखायौ सखायः इति प्रथमा हे सखे हे सखायौ हे सखायः इति संबोधना सखायं सखायौ सखीन् इति द्वितीया सख्या सखीभ्यां सखीभिः इति तृतीया
सख्ये सखीभ्यां सखीभ्यः इति चतुर्थी सख्युः सखीभ्यां सखीभ्यः इति पंचमी सख्युः सख्योः सखीनाम् इति षष्ठी सख्यौ सख्योः सखिषु इति सप्तमी इकारान्तः पुंलिङ्ग पतिशब्दः पतिः पती पतयः इति प्रथमा हे पते हे पती हे पतयः इति संबोधना पतिं पती पतीन् इति द्वितीया पत्या पतिभ्यां पतिभिः इति तृतीया पत्ये पतिभ्यां पतिभ्यः इति चतुर्थी पत्युः पतिभ्यां पतिभ्यः इति पंचमी पत्युः पत्योः पतीनाम् इति षष्ठी पत्यौ पत्योः पतिषु इति सप्तमी इकारान्तः पुंलिङ्ग श्रीपति शब्दः श्रीपतिः श्रीपती श्रीपतयः इति प्रथमा हे श्रीपते हे श्रीपती हे श्रीपतयः इति संबोधना श्रीपतिं श्रीपती श्रीपतीन् इति द्वितीया श्रीपतिना श्रीपतिभ्यां श्रीपतिभिः इति तृतीया श्रीपतये श्रीपतिभ्यां श्रीपतिभ्यः इति चतुर्थी श्रीपतेः श्रीपतिभ्यां श्रीपतिभ्यः इति पंचमी श्रीपतेः श्रीपत्योः श्रीपतीनाम् इति षष्ठी श्रीपतौ श्रीपत्योः श्रीपतिषु इति सप्तमी ऋकारान्तः पुंलिङ्ग नृ शब्दः न नरौ नरः इति प्रथमा हे नः हे नरौ हे नरः इति संबोधना नरं नरौ नॄन् इति द्वितीया नृ नृभ्यां नृभिः इति तृतीया नृ नृभ्यां नृभ्यः इति चतुर्थी नृः नुः नृभ्यां नृभ्यः इति पंचमी नुः नृोः नृणां नॄणाम् इति षष्ठी नरि नृोः नृषु इति सप्तमी उकारान्तस्त्रीलिङ्ग धेनु शब्दः धेनुः धेनु धेनवः इति प्रथमा हे धेनो हे धेनु हे धेनवः इति संबोधना धेनुं धेनु धेनुः इति द्वितीया धेन्वा धेनुभ्यां धेनुभिः इति तृतीया धेन्वै धेनवे धेनुभ्यां धेनुभ्यः इति पंचमी इति चतुर्थी धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः इति पंचमी धेन्वाः धेनोः धेन्वोः धेनूनाम् इति षष्ठी धेन्वां धेनौ धेन्वोः धेनुषु इति सप्तमी ऊकारान्तस्त्रीलिङ्ग वधू शब्दः वधूः वध्वौ वध्वः इति प्रथमा हे वधू हे वध्वौ हे वध्वः इति संबोधना वधूं वध्वौ वधूः इति द्वितीया वध्वा वधूभ्यां वधूभिः इति तृतीया वध्वै वधूभ्यां वधूभ्यः इति चतुर्थी वध्वाः वधूभ्यां वधूभ्यः इति पंचमी वध्वाः वध्वोः वधूनाम् इति षष्ठी वध्वां वध्वोः वधूषु इति सप्तमी ऊकारान्तस्त्रीलिङ्ग भूशब्दः भूः भुवौ भुवः इति प्रथमा हे भूः हे भुवौ हे भुवः इति संबोधना भुवं भुवौ भुवः इति द्वितीया भुवा भूभ्यां भूभिः इति तृतीया भुवै भुवे भूभ्यां भूभ्यः इति चतुर्थी भुवाः भुवः भूभ्यां भूभ्यः इति पंचमी भुवाः भुवः भुवोः भुवां भूनाम् इति षष्ठी
भुवां भुवि भुवोः भूषु इति सप्तमी ओकारान्तः पुंलिङ्ग गो शब्दः गौः गावौ गावः इति प्रथमा हे गौः हे गावौ हे गावः इति संबोधना गां गावौ गाः इति द्वितीया गवा गोभ्यां गोभिः इति तृतीया गवे गोभ्यां गोभ्यः इति चतुर्थी गोः गोभ्यां गोभ्यः इति पंचमी गोः गवोः गवाम् इति षष्ठी गवि गवोः गोषु इति सप्तमी ओकारांत स्त्रीलिंग गो शब्दः गौः गावौ गावः इति प्रथमा हे गौः हे गावौ हे गावः इति संबोधना गां गावौ गाः इति द्वितीया गवा गोभ्यां गोभिः इति तृतीया गवे गोभ्यां गोभ्यः इति चतुर्थी गोः गोभ्यां गोभ्यः इति पंचमी गोः गवोः गवाम् इति षष्ठी गवि गवोः गोषु इति सप्तमी ऐकारान्तः पुंलिङ्ग रै शब्दः राः रायौ रायः इति प्रथमा हे राः हे रायौ हे रायः इति संबोधना रायं रायौ रायः इति द्वितीया राया राभ्यां राभिः इति तृतीया राये राभ्यां राभ्यः इति चतुर्थी रायः राभ्यां राभ्यः इति पंचमी रायः रायोः रायाम् इति षष्ठी रायि रायोः राक्षु रासु इति सप्तमी ऐकारांत स्त्रीलिंग रै शब्दः राः रायौ रायः इति प्रथमा हे राः हे रायौ हे रायः इति संबोधना रायं रायौ रायः इति द्वितीया राया राभ्यां राभिः इति तृतीया राये राभ्यां राभ्यः इति चतुर्थी रायः राभ्यां राभ्यः इति पंचमी रायः रायोः रायाम् इति षष्ठी रायी रायोः रासु इति सप्तमी ओकारान्तः पुंलिङ्ग ग्लौ शब्दः ग्लौः ग्लावौ ग्लावः इति प्रथमा हे ग्लौः हे ग्लावौ हे ग्लावः इति संबोधना ग्लावं ग्लावौ ग्लावः इति द्वितीया ग्लावा ग्लौभ्यां ग्लौभिः इति तृतीया ग्लावे ग्लौभ्यां ग्लौभ्यः इति पंचमी ग्लावः ग्लावोः ग्लावाम् इति षष्ठी ग्लावी ग्लावोः ग्लौषु इति सप्तमी औकारान्त स्त्रीलिंग नौ शब्दः नौः नावौ नावः इति प्रथमा हे नौः हे नावौ हे नावः इति संबोधना नावं नावौ नावः इति द्वितीया नावा नौभ्यां नौभिः इति तृतीया नावे नौभ्यां नौभ्यः इति चतुर्थी नावः नौभ्यां नौभ्यः इति पंचमी नावः नावोः नावाम् इति षष्ठी नावी नावोः नौषु इति सप्तमी इकारान्त नपुंसकलिंग शुचि शब्दः शुचि शुचिनी शुचीनी इति प्रथमा हे शुचे हे शुचि हे शुचिनी हे शुचीनी इति संबोधना शुचि शुचिनी शुचीनी इति द्वितीया शुचिना शुचिभ्यां शुचिभिः इति तृतीया शुचये शुचिने शुचिभ्यां शुचिभ्यः इति चतुर्थी शुचिनः शुचेः शुचिभ्यां शुचिभ्यः इति पंचमी शुचिनः शुचेः शुचिनोः शुच्योः शुचीनाम् इति षष्ठी शुचिनी शुचिनी शुचौ शुचिनोः शुच्योः शुचिषु इति सप्तमी उकारान्त नपुंसकलिंग मृदु शब्दः मृदु मृदुनी मृदूनी इति प्रथमा हे मृदो हे मृदु हे मृदुनी हे मृदूनी इति संबोधना मृदु मृदुनी मृदूनी इति द्वितीया मृदुना मृदुभ्यां मृदुभिः इति तृतीया
मृदुने मृदवे मृदुभ्यां मृदुभ्यः इति पंचमी मृदुनः मृदोः मृदुभ्यां मृदुभ्यः इति पंचमी मृदुनः मृदोः मृदुनोः मृद्वोः मृदूनाम् इति षष्ठी मृदुनी मृदौ मृदुनोः मृद्वोः मृदुषु इति सप्तमी ऋकारान्त नपुंसकलिंग दातृशब्दः दातृ दातृणी दातॄणी इति प्रथमा हे दातः हे दातृ हे दातृणी हे दातॄणी इति संबोधना दातृ दातरि दातृणी दातॄणी इति द्वितीया दातृणा दात्रा दातृभ्यां दातृभिः इति तृतीया दातृणे दात्रे दातृभ्यां दातृभ्यः इति चतुर्थी दातृणः धातुः दातृभ्यां दातृभ्यः इति पंचमी धातृणः धातुः दातृणोः दात्रोः दातॄणाम् इति षष्ठी दातृणी दातरी दातृणोः दात्रोः दातृषु इति सप्तमी आकारांत स्त्रीलिंग अम्बा शब्दः अम्बा अम्बे अम्बाः इति प्रथमा हे अम्ब हे अम्बे हे अम्बाः इति संबोधना अम्बाम् अम्बे अम्बाः इति द्वितीया अम्बया अम्बाभ्याम् अम्बाभिः इति तृतीया अम्बायै अम्बाभ्याम् अम्बाभ्यः इति चतुर्थी अम्बायाः अम्बाभ्याम् अम्बाभ्यः इति पंचमी अम्बायाः अम्बयोः अम्बासु इति सप्तमी अम्बायाम् अम्बयोः अम्बासु इति सप्तमी ईकारांत स्त्रीलिंग स्त्री शब्दः श्री शब्दः श्रीः श्रियौ श्रियः इति प्रथमा हे श्रीः हे श्रियौ हे श्रियः इति संबोधना श्रियं श्रियौ श्रियः इति द्वितीया श्रिया श्रीभ्यां श्रीभिः इति तृतीया श्रियै श्रियये श्रिये श्रीभ्यां श्रीभ्यः इति चतुर्थी श्रियाः श्रियः श्रीभ्यां श्रीभ्यः इति पंचमी श्रियाः श्रियः श्रियोः श्रीणां श्रियाम् इति षष्ठी श्रियां श्रियी श्रियोः श्रीषु इति सप्तमी ईकारांत स्त्रीलिंग स्त्री शब्दः स्त्री स्त्रियौ स्त्रियः इति प्रथमा हे स्त्री हे स्त्रियौ हे स्त्रियः इति संबोधना स्त्रियं स्त्रीं स्त्रियौ स्त्रियः स्त्रीः इति द्वितीया स्त्रिया स्त्रिभ्यां स्त्रीभिः इति तृतीया स्त्रियै स्त्रीभ्यां स्त्रीभ्यः इति चतुर्थी स्त्रियाः स्त्रीभ्यां स्त्रीभ्यः इति पंचमी स्त्रियाः स्त्रियोः स्त्रीणाम् इति षष्ठी स्त्रियां स्त्रियोः स्त्रीषु इति सप्तमी ईकारांत स्त्रीलिंग लक्ष्मी शब्दः लक्ष्मीः लक्ष्म्यौ लक्ष्म्यः इति प्रथमा हे लक्ष्म्यौ हे लक्ष्म्यः इति संबोधना लक्ष्मीं लक्ष्म्यौ लक्ष्मीः इति द्वितीया लक्ष्म्या लक्ष्मीभ्यां लक्ष्मीभिः इति तृतीया लक्ष्म्यै लक्ष्मीभ्यां लक्ष्मीभ्यः इति पंचमी लक्ष्म्याः लक्ष्मीभ्यां लक्ष्मीभ्यः इति पंचमी लक्ष्म्याः लक्ष्म्योः लक्ष्मीणाम् इति षष्ठी लक्ष्म्यां लक्ष्म्योः लक्ष्मीषु इति सप्तमी तकारान्तः पुंलिंग पचत् शब्दः पचन् पचन्तौ पचन्तः इति प्रथमा हे पचन्तौ हे पचन्तः इति संबोधना पचन्तं पचन्तौ पचतः इति द्वितीया पचता पचद्भ्यां पचद्भिः इति तृतीया पचते पचद्भ्यां पचद्भ्यः इति चतुर्थी पचतः पचद्भ्यां पचद्भ्यः इति पंचमी पचतः पचतोः पचताम् इति षष्ठी पचति पचतोः पचत्सु इति सप्तमी जकारान्तं पुंलिंग
राज शब्दः राट् राजौ राजः इति प्रथमा, हे राट् हे राजौ हे राजः इति संबोधना, राजं राजौ राजः इति द्वितीया, राजा राड्भ्यां राड्भिः इति तृतीया, राजे राड्भ्यां राड्भ्यः इति चतुर्थी, राजः राड्भ्यां राड्भ्यः इति पंचमी, राजः राजोः राजाम् इति षष्ठी, राजः राजोः राजाम् इति षष्ठी, राजी राजोः राट्सु इति सप्तमी, धकारांत स्त्रीलिंग क्षुध शब्दः क्षुत् क्षुदौ क्षुदः इति प्रथमा, हे क्षुत् हे क्षुधौ हे क्षुदः इति संबोधना, क्षुदं क्षुधौ क्षुधः इति द्वितीया, क्षुदा क्षुद्भ्यां क्षुद्भिः इति तृतीया, क्षुदे क्षुद्भ्यां क्षुद्भ्यः इति चतुर्थी, क्षुदः क्षुद्भ्यां क्षुद्भ्यः इति पंचमी, क्षुदः क्षुदोः क्षुधाम् इति षष्ठी, क्षुदि क्षुधोः क्षुत्सु इति सप्तमी, सकारान्त नपुंसकलिंग वपुस् शब्दः क्षन्तव्यः, ह्यः अत्र लेखनदोषः आसीत्, अतः स्त्रीलिङ्गशब्दः इति आसीत्, किन्तु वपुस् शब्दः नपुंसि एव अस्ति। सकारान्त नपुंसकलिंग वपुस् शब्दः वपुः वपुषी वपुंषी इति प्रथमा, हे वपुः हे वपुषी हे वपुंषी इति द्वितीया इति संबोधना, वपुः वपुषी वपुंषी इति द्वितीया, वपुषा वपुर्भ्यां वपुर्भिः इति तृतीया, वपुषे वपुर्भ्यां वपुर्भ्यः इति चतुर्थी, वपुषः वपुर्भ्यां वपुर्भ्यः इति पंचमी, वपुषः वपुषोः वपुषाम् इति षष्ठी, वपुषि वपुषोः वपुषु इति सप्तमी। एवं वयं द्वितीयस्तरे विद्यमानान् सर्वान् शब्दान् वयं पठितवन्तः। इदानीं वयं तृतीयस्तरे विद्यमानान् शब्दान् वयम् इदानीं पठामः। एकैकम् एव शब्दं वयं पठन्तः गच्छामः। भवन्तः एतद् स्मरन्तु, प्रतिदिनम् एते शब्दाः स्मरणीयाः। एकवारं वा वयम् एतान् शब्दान् एकवारं वा दिने पठामः, तेन किं भवति, अस्माकं स्मरणे भवति। नास्ति चेत् एषा कक्षा यूट्यूब् मध्ये रक्षिता अस्ति, ततः वयं प्रतिदिनम् एकम् एकं शृण्वन्तः भवामः, तेन किं भवति, पठिताः शब्दाः अस्माकं स्मरणे एव भवति। नास्ति चेत् किं भवति, सर्वेपि शब्दाः मनसः गच्छन्ति, बहिः गच्छन्ति। अतः सर्वं वयं प्रतिदिनम् एकवारं स्मरामः। सामान्यतया यदा वयं मुक्ताः भवामः तस्मिन् समये वयम् एतत् पठामः। इदानीं तृतीयस्तरे विद्यमानान् शब्दान् वयम् इदानीं पठामः। अहं वदामि, भवन्तः अनुवदन्तु। अकारान्तः पुंलिङ्ग सर्वशब्दः। अकारान्तः पुंलिङ्गः सर्वशब्दः। अकारान्तः पुंलिङ्गः सर्वशब्दः। सर्वः सर्वौ सर्वे इति प्रथमा। सर्वः सर्वौ सर्वे इति प्रथमा। सर्वः सर्वौ सर्वे इति प्रथमा। हे सर्व हे सर्वौ हे सर्वे इति संबोधना। हे सर्व हे सर्वौ हे सर्वे इति संबोधना। हे सर्व हे सर्वौ हे सर्वे इति संबोधना। सर्वं सर्वौ सर्वान् इति द्वितीया। सर्वं सर्वौ सर्वान् इति द्वितीया। सर्वं सर्वौ सर्वान् इति द्वितीया। सर्वेण सर्वाभ्यां सर्वैः इति तृतीया। सर्वेण सर्वाभ्यां
सर्वैः इति तृतीया सर्वेण सर्वाभ्यां सर्वैः इति तृतीया सर्वस्मै सर्वाभ्यां सर्वेभ्यः इति चतुर्थी सर्वस्मै सर्वाभ्यां सर्वेभ्यः इति चतुर्थी सर्वस्मै सर्वाभ्यां सर्वेभ्यः इति चतुर्थी सर्वस्मात् सर्वाभ्यां सर्वेभ्यः इति पञ्चमी सर्वस्मात् सर्वाभ्यां सर्वेभ्यः इति पञ्चमी सर्वस्मात् सर्वाभ्यां सर्वेभ्यः इति पञ्चमी सर्वस्य सर्वयोः सर्वेषाम् इति षष्ठी सर्वस्य सर्वयोः सर्वेषाम् इति षष्ठी सर्वस्य सर्वयोः सर्वेषाम् इति षष्ठी सर्वस्मिन् सर्वयोः सर्वेषु इति सप्तमी सर्वस्मिन् सर्वयोः सर्वेषु इति सप्तमी सर्वस्मिन् सर्वयोः सर्वेषु इति सप्तमी समीचीनं सर्वशब्दस्य अर्थः भवति आल् इत्यस्मिन् अर्थे अस्ति नाम सर्वे इति सर्वे नाम सर्वे बालकाः सर्वे पुरुषाः इत्यस्मिन् अर्थे भवति सर्वः इत्यपि अस्ति सर्वः तर्हि सर्वः इत्यस्य कथम् अर्थः अत्र सर्वः नाम आल् इत्यस्मिन् अर्थे एकं भवान् कथं वदति नाम एक समूहार्थे वयं वदामः अत्र सर्वः नाम सः सर्वः समूहः एकः समूहः अस्ति किल तथापि एतस्य प्रयोगः अस्ति एवमेव यथा सर्वशब्दः भवति तथैव विश्वशब्दः एकतरशब्दः एकतमशब्दः अन्यशब्दः इतरशब्दाः सर्वशब्दवत् पुंलिङ्गे भवन्ति तर्हि विश्वशब्दस्य अर्थः भवति सम्पूर्ण विश्वम् इति जगत् इति अस्ति किल प्रपञ्चः इत्यस्मिन् अर्थे अस्ति एकतरा इति शब्दस्य कः अर्थः नाम जनद्वयं भवति तेषु एकः इत्यस्मिन् अर्थे अधुना रामलक्ष्मणः अस्ति तयोः एकं यदा अहम् आह्वातुम् इच्छामि नास्ति चेत् तस्य विषये वक्तुम् इच्छामि तदा एकतरशब्दं वयं वदामः नाम जनद्वये कश्चित् एकः इत्यस्मिन् अर्थे एकतमा इति शब्दस्य कः अर्थः बहवः सन्ति तेषु एकः इत्यर्थः एकतमशब्दः नाम सहस्रजनाः सन्ति तेषु एकम् अहं चिनोमि तत्र वयम् एकतमशब्दस्य प्रयोगं कर्तुं शक्नुमः एवमेव अन्यशब्दस्य अर्थः अन्ये इत्यस्मिन् अर्थे अन्ये इत्यस्मिन् अर्थे तस्य प्रयोगः भवति एवमेव इतरशब्दः अस्ति इतरशब्दस्यापि अर्थः भवति अदर् इत्यस्मिन् अर्थे भवति एवमेव सर्वशब्दः स्त्रियाम् अपि अस्ति समानः अर्थः यथा सर्वशब्दस्य पुंलिङ्गे यः अर्थः अस्ति सः एव शब्दः अत्र सर्वा स्त्रीलिङ्गे अस्ति सर्वाः बालिकाः आह्वयतु इति अवगतवन्तः सर्वाः बालिकाः क्रीडाङ्गणे क्रीडन्ति एवं वयं सर्वशब्दस्य प्रयोगं कर्तुं शक्नुमः तर्हि एनं शब्दं वयं वदामः आकारान्तस्त्रीलिङ्ग सर्वा शब्दः आकारान्तस्त्रीलिङ्गः सर्वा शब्दः आकारान्तस्त्रीलिङ्गः सर्वा शब्दः सर्वा सर्वे सर्वाः इति प्रथमा सर्वा सर्वे सर्वाः इति प्रथमा सर्वा सर्वे सर्वाः इति प्रथमा हे सर्वे हे सर्वे हे सर्वाः इति सम्बोधना हे सर्वा हे सर्वे हे सर्वाः इति सम्बोधना हे सर्वे हे सर्वे हे सर्वाः इति सम्बोधना सर्वां सर्वे सर्वाः इति द्वितीया सर्वां
सर्वे सर्वाः इति द्वितीया सर्वां सर्वे सर्वाः इति द्वितीया सर्वया सर्वाभ्यां सर्वाभिः इति तृतीया सर्वया सर्वाभ्यां सर्वाभिः इति तृतीया सर्वया सर्वाभ्यां सर्वाभिः इति तृतीया सर्वस्यै सर्वाभ्यां सर्वाभ्यः इति चतुर्थी सर्वस्यै सर्वाभ्यां सर्वाभ्यः इति चतुर्थी सर्वस्यै सर्वाभ्यां सर्वाभ्यः इति चतुर्थी सर्वस्याः सर्वाभ्यां सर्वाभ्यः इति पंचमी सर्वस्याः सर्वाभ्यां सर्वाभ्यः इति पंचमी सर्वस्याः सर्वाभ्यां सर्वाभ्यः इति पंचमी सर्वस्याः सर्वयोः सर्वासाम् इति षष्ठी सर्वस्याः सर्वयोः सर्वासाम् इति षष्ठी सर्वस्याः सर्वयोः सर्वासाम् इति षष्ठी सर्वस्यां सर्वयोः सर्वासु इति सप्तमी सर्वस्यां सर्वयोः सर्वासु इति सप्तमी सर्वस्यां सर्वयोः सर्वासु इति सप्तमी उत्तमं यथा तत्र सर्वशब्दे यथा विश्व एकतर इत्यादयः शब्दाः आसन् तथैव अत्रापि तेव शब्दाः सन्ति तेषामपि अर्थः समानः अर्थे स्त्रियाम् एतस्य प्रयोगः भवति सर्वशब्दस्य सर्वनामसंज्ञा अस्ति सर्वशब्दस्य सर्वनामसंज्ञा अस्ति तत्तु भवन्तः स्मरन्तु नाम केभ्यश्चित् शब्देभ्यः सर्वनाम इति संज्ञां दत्तवन्तः एतस्य सर्वशब्दस्यापि सर्वनामसंज्ञा अस्ति इदानीं नपुंसी कथं भवति इति वयं पठामः अकारान्त नपुंसकलिङ्ग सर्वशब्दः अकारान्त नपुंसकलिङ्गः सर्वशब्दः अकारान्त नपुंसकलिङ्गः सर्वशब्दः सर्वं सर्वे सर्वाणि इति प्रथमा सर्वं सर्वे सर्वाणि इति प्रथमा सर्वं सर्वे सर्वाणि इति प्रथमा हे सर्व हे सर्वे हे सर्वाणि इति संबोधना हे सर्व हे सर्वे हे सर्वाणि इति संबोधना हे सर्व हे सर्वे हे सर्वाणि इति संबोधना सर्वं सर्वे सर्वाणि इति द्वितीया सर्वं सर्वे सर्वाणि इति द्वितीया सर्वं सर्वे सर्वाणि इति द्वितीया सर्वेण सर्वाभ्यां सर्वैः इति तृतीया सर्वेण सर्वाभ्यां सर्वैः इति तृतीया सर्वेण सर्वाभ्यां सर्वैः इति तृतीया सर्वस्मै सर्वाभ्यां सर्वेभ्यः इति चतुर्थी सर्वस्मै सर्वाभ्यां सर्वेभ्यः इति चतुर्थी सर्वस्मै सर्वाभ्यां सर्वेभ्यः इति चतुर्थी सर्वस्मात् सर्वाभ्यां सर्वेभ्यः इति पंचमी सर्वस्मात् सर्वाभ्यां सर्वेभ्यः इति पंचमी सर्वस्मात् सर्वाभ्यां सर्वेभ्यः इति पंचमी सर्वस्य सर्वयोः सर्वेषाम् इति षष्ठी सर्वस्मिन् सर्वयोः सर्वस्य सर्वयोः सर्वेषाम्
इति षष्ठी सर्वस्य सर्वयोः सर्वेषाम् इति षष्ठी सर्वस्मिन् सर्वयोः सर्वेषु इति सप्तमी सर्वस्मिन् सर्वयोः सर्वेषु इति सप्तमी सर्वस्मिन् सर्वयोः सर्वेषु इति सप्तमी उत्तमम्। अत्र केवलं विश्व एवमेव एकतरशब्दः भवति। यथा अन्यत्र तत्र भिन्नाः अपि शब्दाः आसन्, किन्तु अत्र शब्दद्वयं भवति, विश्व एवमेव एकतरशब्दः, एवमपि अन्ये अपि शब्दाः सन्ति। तर्हि वयम् इदानीम् अन्यदेकं शब्दं पठामः। अकारान्तनपुंसकलिङ्ग अन्यशब्दः। अकारान्तनपुंसकलिङ्गः अन्यशब्दः अकारान्तनपुंसकलिङ्गः अन्यशब्दः अन्यशब्दस्य अर्थं तु भवन्तः अवगतवन्तः एव। अन्य नाम अन्यत् इत्यस्मिन् अर्थे अस्ति, अदर् इत्यस्मिन् अर्थे अस्ति। नपुंसकलिङ्गे अस्ति एषः शब्दः। अन्यशब्दः अस्ति, अकारान्त नपुंसकलिङ्गशब्दः अस्ति। अन्यत् पुस्तकम् आनयतु, एतत् पुस्तकं मास्तु अन्यत् पुस्तकम् आनयतु, अन्यत् मधुरम् आनयतु, अहं खादामि, एवं वदामः किल। एषः एव शब्दः अस्ति तत्र अन्यशब्दः। अन्यत्, अन्ये, अन्यानि इति प्रथमा। अन्यत्, अन्ये, अन्यानि इति प्रथमा अन्यत्, अन्ये, अन्यानि इति प्रथमा हे अन्यत्, हे अन्ये, हे अन्यानि इति सम्बोधना। हे अन्यत्, हे अन्ये, हे अन्यानि इति सम्बोधना हे अन्यत्, हे अन्ये, हे अन्यानि इति सम्बोधना अन्यत्, अन्ये, अन्यानि इति द्वितीया। अन्यत्, अन्ये, अन्यानि इति द्वितीया अन्यत्, अन्ये, अन्यानि इति द्वितीया अन्येन, अन्याभ्याम्, अन्यैः इति तृतीया। अन्येन, अन्याभ्याम्, अन्यैः इति तृतीया अन्येन, अन्याभ्याम्, अन्यैः इति तृतीया अन्यस्मै, अन्याभ्याम्, अन्येभ्यः इति चतुर्थी। अन्यस्मै, अन्याभ्याम्, अन्येभ्यः इति चतुर्थी अन्यस्मै, अन्याभ्याम्, अन्येभ्यः इति चतुर्थी अन्यस्मात्, अन्याभ्याम्, अन्येभ्यः इति पञ्चमी। अन्यस्मात्, अन्याभ्याम्, अन्येभ्यः इति पञ्चमी अन्यस्मात्, अन्याभ्याम्, अन्येभ्यः इति पञ्चमी अन्यस्य, अन्ययोः, अन्येषाम् इति षष्ठी। अन्यस्य, अन्ययोः, अन्येषाम् इति षष्ठी अन्यस्य, अन्ययोः, अन्येषाम् इति षष्ठी अन्यस्मिन्, अन्ययोः, अन्येषु इति सप्तमी। अन्यस्मिन्, अन्ययोः, अन्येषु इति सप्तमी अन्यस्मिन्, अन्ययोः, अन्येषु इति सप्तमी यथा अन्यत् शब्दः भवति तथैव एकतमशब्दः, अन्यतरशब्दः, इतरशब्दः अपि भवति। अन्यतरशब्दस्य अपि सः एव अर्थः। यः अर्थः नाम नाम पुस्तकद्वयं भवति, तेषु एकं पुस्तकम् इति चिन्तयन्तु। अत्र किमस्ति, धातुपरिचय इति पुस्तकम् अस्ति, तथैव शब्दरूपसङ्ग्रहः इति एकं पुस्तकम् अस्ति। अनयोः एकं पुस्तकम् आनयतु इति वक्तुम् अन्यतरशब्दस्य प्रयोगं कुर्मः। अन्यतर इति नाम पुस्तकद्वये एकम् इत्यर्थः, एकम् आनयतु, तस्मिन् अर्थे अन्यतरशब्दस्य प्रयोगं वयं कुर्मः। एवमेव एकतमशब्दः, एकतमशब्दस्य अर्थः अस्ति बहुषु एकम् इति, नाम शतेषु एकं,
पुस्तकेषु अन्यतमं एकतमं पुस्तकम् एतदस्ति इति वयं वदामः। नाम बहूनि पुस्तकानि सन्ति, तेषु एतत् पुस्तकं सम्यक् अस्ति यद् वदामः तत्र वयम् एकतमम् इति एकतमशब्दस्य उपयोगं कुर्मः। इतरशब्दस्य तु अर्थं भवन्तः जानन्ति एव, अदर् इत्यस्मिन् अर्थे अस्ति, अन्यत् इत्यस्मिन् अर्थे अस्ति। तर्हि इदानीं भिन्नम् एकं शब्दं पठामः वा? अकारान्तः पुंलिङ्ग पूर्वशब्दः। अकारान्तपुंलिङ्गः पूर्वशब्दः। अकारान्तपुंलिङ्गः पूर्वशब्दः। पूर्वशब्दस्य कः अर्थः तर्हि? पूर्वशब्दस्य अर्थद्वयमस्ति। एकमस्ति पूर्वम् इति, बिफोर् इत्यस्मिन् अर्थे अपि अस्ति। पुनः पूर्व इति एकम्, एतद् किं नाम ईस्ट् इति वयं वदामः, दिक् भवति एका दिक् अस्ति किल, ईस्ट् वेस्ट् इति वदामः, तस्मिन् अर्थे अपि एषः शब्दः अस्ति। पूर्वशब्दस्य अर्थद्वयम्, एकं तु बिफोर् इत्यस्मिन् अर्थे, पूर्वम्, अहं पूर्वं बेङ्गळूरुनगरे आसम् एवं वयं वदामः, तस्मिन् अर्थे अपि अस्ति। एवमेव दिक् इत्यस्मिन् अर्थे अपि अस्ति, पूर्वदिशि इत्यस्मिन् अर्थे अपि एषः शब्दः अस्ति। पूर्वः, पूर्वौ, पूर्वे, पूर्वाः इति प्रथमा। पूर्वः, पूर्वौ, पूर्वे, पूर्वाः इति प्रथमा। पूर्वः, पूर्वौ, पूर्वे, पूर्वाः इति प्रथमा। हे पूर्वा, हे पूर्वौ, हे पूर्वे, हे पूर्वाः इति संबोधना। हे पूर्व, हे पूर्वौ, हे पूर्वे, हे पूर्वाः इति संबोधना। हे पूर्वे, हे पूर्वौ, हे पूर्वे, हे पूर्वाः इति संबोधना। पूर्वं, पूर्वौ, पूर्वान् इति द्वितीया। पूर्वं, पूर्वौ, पूर्वान् इति द्वितीया। पूर्वं, पूर्वौ, पूर्वान् इति द्वितीया। पूर्वेण, पूर्वाभ्यां, पूर्वैः इति तृतीया। पूर्वेण, पूर्वाभ्यां, पूर्वैः इति तृतीया। पूर्वेण, पूर्वाभ्यां, पूर्वैः इति तृतीया। पूर्वस्मै, पूर्वाभ्यां, पूर्वेभ्यः इति चतुर्थी। पूर्वस्मै, पूर्वाभ्यां, पूर्वेभ्यः इति चतुर्थी। पूर्वस्मै, पूर्वाभ्यां, पूर्वेभ्यः इति चतुर्थी। पूर्वस्मात्, पूर्वात्, पूर्वाभ्यां, पूर्वेभ्यः इति पञ्चमी। पूर्वस्मात्, पूर्वात्, पूर्वाभ्यां, पूर्वेभ्यः इति पञ्चमी। पूर्वस्मात्, पूर्वात्, पूर्वाभ्यां, पूर्वेभ्यः इति पञ्चमी। पूर्वस्य, पूर्वयोः, पूर्वेषाम् इति षष्ठी। पूर्वस्य, पूर्वयोः, पूर्वेषाम् इति षष्ठी। पूर्वस्य, पूर्वयोः, पूर्वेषाम् इति षष्ठी। पूर्वस्मिन्, पूर्वे, पूर्वयोः, पूर्वेषु इति सप्तमी। पूर्वस्मिन्, पूर्वयोः, पूर्वेषु इति सप्तमी। पूर्वस्मिन्, पूर्वयोः, पूर्वेषु इति सप्तमी। उत्तमम्। अत्र संबोधना विभक्तौ बहुवचने हे पूर्वाः इति विसर्गः अस्ति एव, अत्र संशयः मास्तु। अत्र यथा पूर्वशब्दः अस्ति तथैव परशब्दः अस्ति, अवरशब्दः, दक्षिण, उत्तरशब्दः अपि पूर्वशब्दवत् भवति। दक्षिण नाम दक्षिणदिशि इत्यस्मिन् अर्थे, उत्तर नाम उत्तरदिशि इत्यस्मिन् अर्थे अपि अस्ति, रैट् इत्यस्मिन् अर्थे अपि अस्ति, लेफ्ट् इत्यस्मिन् अर्थे अपि दक्षिण उत्तरशब्दस्य प्रयोगं वयं कुर्मः।
अवर इत्यस्मिन् अर्थः भवति लास्ट् इत्यस्मिन् अर्थे भवति, अन्तिम इत्यस्मिन् अर्थे। अवरः छात्रः एषः इति वयं वदामः, नाम लास्ट् वन् इति वदामः किल, तस्मिन् अर्थे अवरशब्दस्य प्रयोगः अस्ति। एवमेव अन्येषामपि शब्दानां प्रयोगः भवति। एवम् अन्यान् शब्दान् वयम् अग्रिमायां कक्षायां पठामः। एवमेव इतोपि बहवः शब्दाः सन्ति, तान् सर्वान् वयम् अग्रिमायां कक्षायां पठामः। इदानीं वयं धातूनां विषये किञ्चित् अध्ययनं कुर्मः। वयं ह्यः एव चर्चां कृतवन्तः आस्म, लङ्लकारः भूतकाले भवति इति अस्माकं चर्चा आसीत्। तर्हि भूतकालस्तु बहु संस्कृते त्रिप्रकारकः भूतकालः अस्ति। एकः अद्यतनभूतकालः, द्वितीयः नाम यत् अद्यतनं भूतकालं नास्ति सः भूतकालः। अन्यः एकः भवति परोक्षे, यद् अहं चक्षुषा न दृष्टवान् तादृशः अपि भूतकालः अस्ति। अतः भूतकालत्रयमस्ति। तर्हि लङ्लकारः कस्मिन् अर्थे एतस्य प्रयोगः, नाम भूतकालत्रये कस्मिन् भूतकाले एतस्य प्रयोगः भवति, नाम यत् अद्यतनं भूतः न स्यात्, नाम अद्यतनं भूतकालः यः नास्ति तस्मिन् अर्थे लङ्लकारस्य प्रयोगः भवति। नाम ह्यस्तन भूतकालविषये लङ्लकारः भवति। अद्य प्रातः अहम् अखादम् इति वक्तुं न शक्नोति, किमर्थम्, एषः अद्यतनभूतकालः अस्ति। अतः लङ्लकारस्य प्रयोगः केवलं ह्यः या घटना घटिता तां घटनां प्रकटीकर्तुं लङ्लकारस्य उपयोगं वयं कुर्मः, न तु अद्य या घटना घटिता तस्याः विषये वयं वक्तुं लङ्लकारस्य उपयोगं कर्तुं न शक्नुमः। तत्र लुङ्लकारस्य प्रयोगं वयं कर्तुं शक्नुमः, लुङ्लकारस्य। अतः स्मरणे भवतु, लङ्लकारस्य प्रयोगः ह्यस्तनविषये वक्तुं वयम् एतस्य उपयोगं कुर्मः। अतः भवन्तः एवं वक्तुं न शक्नुवन्ति, मम अल्पाहारः अभवत् इति वक्तुं वयं न शक्नुमः, दोषः भवति। किमर्थं नाम अभवत् इति लङ्लकारस्य रूपं भवति, अल्पाहारः तु इदानीं समाप्तं मम। तर्हि एषः भूतकालः अद्यतनभूतकालः अस्ति। अतः अद्यतनभूतकालार्थे लङ्लकारः न भवति, ह्यस्तनभूतकालार्थे लङ्लकारस्य प्रयोगः भवति। अतः स्मरणे भवतु, लङ्लकारस्य प्रयोगः सर्वदा ह्यस्तन, नाम बिफोर् 24 अवर्स् मध्ये या घटना घटिता तदनन्तरं यद् अभवत् तद् वक्तुं वयम् एतस्य उपयोगं कुर्मः। नाम ह्यस्तनभूतकालस्य विषये वक्तुं लङ्लकारस्य प्रयोगं कुर्मः। तर्हि एतेषाम् एकवारं पारायणं कुर्मः वा वयं। परस्मैपदी भूतकाले लङ्लकारः तु ताम् अन् सु तं त अं व म। पुनः एकवारं वदामः, एते प्रत्ययाः एव प्रधानाः भवन्ति। पुनः एकवारं मननं कुर्मः। परस्मैपदी भूतकाले लङ्लकारः तु ताम् अन् सु तं त अं व म। परस्मैपदी भूतकाले लङ्लकारः पठव्यक्तायां वाचि पठति, अपठत् अपठताम् अपठन्, अपठः अपठतम् अपठत, अपठम् अपठाव अपठाम। कस्यचित् मनसि संशयः स्यात्, तर्हि अत्र किमर्थम् अकारः श्रूयते, अकारः तु न भवेत् किल इति। किन्तु किमस्ति, लङ्लकारे अडागमस्य आगमः भवति, नाम अकारस्य आगमः अट् इति भवति, तत्र केवलम् अकारः इति अवशिष्यते। सः अकारः धातोः पूर्वं भवति, अतः लङ्लकारे सर्वत्र अकारः श्रूयते। परस्मैपदी भूतकाले लङ्लकारः दृशि प्रेक्षणे पश्यति, अपश्यत् अपश्यताम् अपश्यन्, अपश्यः अपश्यतम् अपश्यत, अपश्यम् अपश्याव अपश्याम।
परस्मैपदी भूतकाले लङ्लकारः गमृलगतौ गच्छति अगच्छत् अगच्छताम् अगच्छन् अगच्छः अगच्छतम् अगच्छत अगच्छम् अगच्छाव अगच्छाम परस्मैपदी भूतकाले लङ्लकारः पापाने पिबति अपिबत् अपिबताम् अपिबन् अपिबः अपिबतम् अपिबत अपिबम् अपिबाव अपिबाम परस्मैपदी भूतकाले लङ्लकारः ष्ठागतिनिवृत्तौ तिष्ठति अतिष्ठत् अतिष्ठताम् अतिष्ठन् अतिष्ठः अतिष्ठतम् अतिष्ठत अतिष्ठम् अतिष्ठाव अतिष्ठाम परस्मैपदी भूतकाले लङ्लकारः नृतिगात्रविक्षेपे नृत्यति अनृत्यत् अनृत्यताम् अनृत्यन् अनृत्यः अनृत्यतम् अनृत्यत अनृत्यम् अनृत्याव अनृत्याम परस्मैपदी भूतकाले लङ्लकारः भूसत्तायां भवति अभवत् अभवताम् अभवन् अभवः अभवतम् अभवत अभवम् अभवाव अभवाम परस्मैपदी भूतकाले लङ्लकारः गै शब्दे गायति अगायत् अगायताम् अगायन् अगायः अगायतम् अगायत अगायम् अगायाव अगायाम परस्मैपदी भूतकाले लङ्लकारः जीजये जयति अजयत् अजयताम् अजयन् अजयः अजयतम् अजयत अजयम् अजयाव अजयाम इदानीम् अहं वदामि भवन्तः अपि अनुवदन्तु द्विवारम् अनुवदामः परस्मैपदी भूतकाले लङ्लकारः दान् दाने यच्छति अयच्छत् अयच्छताम् अयच्छन् अयच्छः अयच्छतम् अयच्छत अयच्छम् अयच्छाव अयच्छाम परस्मैपदी भूतकाले लङ्लकारः दान् दाने यच्छति अयच्छत् अयच्छताम् अयच्छन् अयच्छः अयच्छतम् अयच्छत अयच्छम् अयच्छाव अयच्छाम परस्मैपदी भूतकाले लङ्लकारः दान् दाने यच्छति अयच्छत् अयच्छताम् अयच्छन् अयच्छः अयच्छतम् अयच्छत अयच्छम् अयच्छाव अयच्छाम परस्मैपदी भूतकाले लङ्लकारः इष इच्छायाम् इच्छति ऐच्छत् ऐच्छताम् ऐच्छन् ऐच्छः ऐच्छतम् ऐच्छत ऐच्छम् ऐच्छाव ऐच्छाम परस्मैपदी भूतकाले लङ्लकारः इष् इच्छायाम् इच्छति ऐच्छत् ऐच्छताम् ऐच्छन् ऐच्छः ऐच्छतम् ऐच्छत ऐच्छम् ऐच्छाव ऐच्छाम परस्मैपदी भूतकाले लङ्लकारः इष् इच्छायाम् इच्छति ऐच्छत् ऐच्छताम् ऐच्छन् ऐच्छः ऐच्छतम् ऐच्छत ऐच्छम् ऐच्छाव ऐच्छाम भवतां मनसि इदानीं संशयः स्यात् अरे भवान् इदानीमेव उक्तवान् आसीत् लङ्लकारे धातोः पूर्वम् अकारः आगच्छति अत्र तु अकारः नास्ति ऐकारः अस्ति एतत् कथं भवति इति सत्यम् इ अकारः आगतः आसीत् किम् अभूत् तत्र ईकारः अस्ति अकारस्य इकारस्य मेलनेन सन्धिः भवति तदा किं भवत् ऐ इति सन्धिः भूत्वा ऐकारः अभवत् अ प्लस् इ इस् इक्वल् टु ऐ इति अभवत् अतः ऐच्छत् इति अभवत् परस्मैपदी भूतकाले लङ्लकारः पृच्छ ज्ञीप्सायां पृच्छति अपृच्छत् अपृच्छताम् अपृच्छन् अपृच्छः अपृच्छतम् अपृच्छत अपृच्छम् अपृच्छाव अपृच्छाम
परस्मैपदी भूतकाले लङ्लकारः पृथग्दीप्सायां पृच्छति अपृच्छत् अपृच्छताम् अपृच्छन् अपृच्छः अपृच्छतम् अपृच्छत अपृच्छम् अपृच्छाव अपृच्छाम परस्मैपदी भूतकाले लङ्लकारः पृथग्दीप्सायां पृच्छति अपृच्छत् अपृच्छताम् अपृच्छन् अपृच्छः अपृच्छतम् अपृच्छत अपृच्छम् अपृच्छाव अपृच्छाम परस्मैपदी भूतकाले लङ्लकारः दंश दशने दशति अदशत् अदशताम् अदशन् अदशः अदशतम् अदशत अदशम् अदशाव अदशाम परस्मैपदी भूतकाले लङ्लकारः दशने दशति अदशत् अदशताम् अदशन् अदशः अदशतम् अदशत अदशम् अदशाव अदशाम परस्मैपदी भूतकाले लङ्लकारः दशने दशति अदशत् अदशताम् अदशन् अदशः अदशतम् अदशत अदशम् अदशाव अदशाम समीचीनम् परस्मैपदी भूतकाले लङ्लकारः रुह बीजजन्मनि प्रादुर्भावे च रोहति अरोहत् अरोहताम् अरोहन् अरोहः अरोहतम् अरोहत अरोहम् अरोहाव अरोहाम परस्मैपदी भूतकाले लङ्लकारः रुहबीजजन्मनि प्रादुर्भावे च रोहति अरोहत् अरोहताम् अरोहन् अरोहः अरोहतम् अरोहत अरोहम् अरोहाव अरोहाम परस्मैपदी भूतकाले लङ्लकारः रुहबीजजन्मनि प्रादुर्भावे च रोहति अरोहत् अरोहताम् अरोहन् अरोहः अरोहतम् अरोहत अरोहम् अरोहाव परस्मैपदी भूतकाले लङ्लकारः प्लवनतरणयोः तरति अतरत् अतरताम् अतरन् अतरः अतरतम् अतरत अतरम् अतराव अतराम परस्मैपदी भूतकाले लङ्लकारः त्रिप्लवनतरणयोः तरति अतरत् अतरताम् अतरन् अतरः अतरतम् अतरत अतरम् अतराव अतराम परस्मैपदी भूतकाले लङ्लकारः त्रिप्लवनतरणयोः तरति अतरत् अतरताम् अतरन् अतरः अतरतम् अतरत अतरम् अतराव अतराम उत्तमम् इदानीं वयम् आत्मनेपदिनि विद्यमानानां धातूनां रूपाणि पठामः तर्हि परस्मैपदिनि एतावन्तः एव धातवः वा इति प्रश्नः स्यात् भवतां न इतोपि बहवः धातवः सन्ति केवलम् एतद् नाम केवलं मार्गदर्शनाय एते धातवाः अत्र पठिताः सन्ति इतोपि अन्ये धातवाः अपि यथा पट् धातुः अस्ति तथैव भिन्नाः धातवः अपि तथैव भवन्ति इत्यर्थः अतः भवन्तः अन्यान् अपि पठितुं शक्नुवन्ति न केवलम् एतावन्तः एव धातवः इति नियमः नास्ति इदानीं परस्मैपदिनि पठामः यथा आत्मनेपदिनि भूतकालं वक्तुं केचन प्रत्ययाः आसन् तथैव अत्रापि आत्मनेपदिनि अपि प्रत्ययाः सन्ति यदि वयम् एतान् प्रत्ययान् यदि कण्ठस्थं कुर्मः तर्हि सरलतया वयम् आत्मनेपदिनि विद्यमानानां धातूनां लङ्लकारस्य रूपाणि वक्तुं वयं शक्नुमः अतः एतत् आद्यम् अस्माकं कर्तव्यम् अस्ति एतद् वयं सम्यक् मननं कुर्मः सम्यक् कण्ठस्थं कुर्मः अहं वदामि भवन्तः अनुवदन्तु आत्मनेपदी भूतकाले लङ्लकारः आत्मनेपदी भूतकाले लङ्लकारः आत्मनेपदी भूतकाले लङ्लकारः त इताम् अन्त थाः इथां द्वम् इ वहि महि त इताम् अन्त थाः इथां ध्वम् इ वहि महि
त त इताम् अन्त थाः इथां त्वम् इ वहि महि पुनः एकवारं पठामः। त इताम् अन्त थाः इथां ध्वम् इ वहि महि। त इताम् अन्त थाः इथां त्वम् इ वहि महि। परस्मैपदी आत्मनेपदी भूतकाले लङ्लकारः वन्द अभिवादनस्तुत्योः वन्दते अवन्दत अवन्देताम् अवन्दन्त अवन्दथाः अवन्देथाम् अवन्दद्वम् अवन्दे अवन्दावहि अवन्दामहि। आत्मनेपदी भूतकाले लङ्लकारः वन्द अभिवादनस्तुत्योः वन्दते अवन्दत अवन्दन्त अवन्दथाः अवन्देथाम् अवन्दध्वम् अवन्दे अवन्दावहि अवन्दामहि। आत्मनेपदी भूतकाले लङ्लकारः वन्द अभिवादनस्तुत्योः वन्दते अवन्दत अवन्देताम् अवन्दन्त अवन्दथाः अवन्देथाम् अवन्दध्वम् अवन्दे अवन्दावहि अवन्दामहि। आत्मनेपदी भूतकाले लङ्लकारः वृद्धौ वर्धते अवर्धत अवर्धेताम् अवर्धन्त अवर्धथाः अवर्धेथाम् अवर्धद्वम् अवर्धे अवर्धावहि अवर्धामहि। आत्मनेपदी भूतकाले लङ्लकारः वृद्धौ वर्धते अवर्धत अवर्धेताम् अवर्धन्त अवर्धताः अवर्धेताम् अवर्धध्वम् अवर्धै अवर्धावहै अवर्धामहि। अवर्धावहि अवर्धामहि। अवर्धे अवर्धावहि अवर्धामहि। पुनः एकवारम्। आत्मनेपदी भूतकाले लङ्लकारः वृद्धौ वर्धते अवर्धत अवर्धेताम् अवर्धन्त अवर्धताः अवर्धेताम् अवर्धध्वम् अवर्धै अवर्धावहै अवर्धामहि अवर्धामहि। अवर्धे अवर्धावहि अवर्धामहि इति भवति। आत्मनेपदी भूतकाले लङ्लकारः शुभदीप्तौ शोभते अशोभत अशोभेताम् अशोभन्त अशोभथाः अशोभेथाम् अशोभद्वम् अशोभे अशोभावहि अशोभामहि। आत्मनेपदी भूतकाले लङ्लकारः शुभदीप्तौ शोभते शोभत अशोभत अशोभेताम् अशोभन्त अशोभन्त अशोभथाः अशोभेथाम् अशोभध्वम् अशोभे अशोभावहि अशोभामहि। आत्मनेपदी भूतकाले लङ्लकारः विदसत्तायां विद्यते अविद्यत अविद्येताम् अविद्यन्त अविद्यथाः अविद्येथाम् अविद्यद्वम् अविद्ये अविद्यावहि अविद्यामहि। आत्मनेपदी भूतकाले लङ्लकारः विदसत्तायां विद्यते अविद्यत अविद्येताम् अविद्यन्त अविद्यथाः अविद्येताम् अविद्यध्वम् अविद्ये अविद्यावहि अविद्यामहि। उत्तमम्। आत्मनेपदी भूतकाले लङ्लकारः जी प्रादुर्भावे जायते अजायत अजायेताम् अजायन्त अजायथाः अजायेथाम् अजायध्वम् अजाये अजायावहि अजायामहि। आत्मनेपदी भूतकाले लङ्लकारः जनि प्रादुर्भावे जायते अजायत अजायेताम् अजायन्त अजायथाः अजायेथाम् अजायध्वम् अजाये अजायावहि अजायामहि।
आत्मनेपदी भूतकाले लङ्लकारः मृङ् प्राणत्यागे म्रियते अम्रियत अम्रियेताम् अम्रियन्त अम्रियथाः अम्रियेथाम् अम्रियध्वम् अम्रिये अम्रियावहि अम्रियामहि। आत्मनेपदी भूतकाले लङ्लकारः मृङ् प्राणत्यागे म्रियते अम्रियत अम्रियेताम् अम्रियन्त अम्रियथाः अम्रियेथाम् अम्रियध्वम् अम्रिये अम्रियावहि अम्रियामहै। समीचीनम्। इतोपि उभयपदी धातून् वयं श्वः अग्रिमायां कक्षायां वयम् उभयपदी धातूनां विषये वयं पठामः। अद्य वयं लङ्लकारस्य रूपाणि वयं पुनः पठितवन्तः। लङ्लकारस्य प्रयोगः कस्मिन् अर्थे भवति इति भवतां स्पष्टता अभूत् इति अहं चिन्तयामि। नाम अद्यतन भूतकाले लङ्लकारस्य प्रयोगः न भवति। ह्यः या घटना घटिता तस्याः विषये वक्तुं लङ्लकारस्य प्रयोगं वयं कुर्मः। लङ्लकारस्य प्रयोगः नाम भूतकालः संस्कृते त्रिप्रकारकः भूतकालः अस्ति। अद्यतनभूतकालः, अनद्यतनभूतकालः। अनद्यतन नाम न अद्यतनभूतः इति। अद्यतनभूतकालः यः नास्ति सः इति। पुनः परोक्षे लिट् इति अस्ति, नाम परोक्षस्य एकः भूतकालः अस्ति, तस्मिन् अपि अर्थे प्रयोगः भवति। तर्हि लङ्लकारस्य प्रयोगः भवति न अद्यतन, अनद्यतने लङ् इति अस्ति, नाम ह्यस्तन विषये वक्तुं लङ्लकारस्य प्रयोगं वयं कुर्मः। एषः विषयः भवतां स्पष्टः भवेत्। शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। शुभरात्रिः।